नमस्ते गाढवत्याय नमस्ते दक्षिणाग्ने महावीराय महादेवी नमो नमः काण्डदेववास्याय ब्रह्मस्वरूपिणे वर्गापुरधर्मयज्ञेशाय नमो नमः यज्ञेशाच्युत गोविन्द माधव नन्दकेशव कृष्ण विष्णु ऋषिकेश वासुदेव नमोऽस्ते आये वाचामसेन्द्रे वाग्ध्यात्माकृते स्वभावात् रोमेद्यत् सकलं परस्मै नारायणाय समर्पयामि पुष्पं मात्राहीनं च भवेत् सर्वं श्रीमहादेव नारायण नमोऽस्ते मात्राणि पुष्पाक्षराणि च न्यूनानि गात्रयुक्तानि क्षमस्व पुरुषोत्तम यत्करोमि दर्शनामि यज्जोऽहमि ददामि यत्तपस्यामि भगवन्तत्तदोऽहं ब्रह्माग्नौ ब्रह्मणाहुतं ब्रह्मकर्मसमाधिनां क्रियाहीनं भक्तिहीनं जरासन यद्दुदं परिपूर्णं तदस्तुते प्रायश्चित्तानि शेषानि तपः कर्मात्मकानि वै यानि तेषां विशेषाणां श्रीकृष्णानुस्मरणं परम् श्रीकृष्ण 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 विघ्नेश्वराय नमः योगलक्ष्मीनायकासमेत श्रीभागवतब्रह्मणे नमः सर्वं श्री योगलक्ष्मीनायकासमेत श्रीभागवतसिंहार्पणमस्तु।